श्री हरये नमः श्री श्री हरये नमः गोपिका जीवन स्मरणम् गोविंद श्री सुग उवाच अथ तस्मात् परतः त्रयोवचलक्षयो जनांतरतो यत्तद्विष्णो परमं पदम् अभिवदन्ति यत्र महाभागवतो ध्रुवग उत्तानपादिरग्निनेन्द्रेण प्रजापतिना कश्यपेन धर्मेण च समकालयुग्भिः सभगुमानम् दक्षिणतः कजमान इदानीमपि कल्पजीविनाम् आजीव्यगोपास्ते तस्यैकानुभावगुपवर्णितः स हि सर्वेषाम् ज्योतिर्गणानाम् गृहनक्षत्रादीनाम् अनिमेषेणाम् व्यक्तरम्मसा भगवता कालेन भ्राम्यमाणानाम् स्थानुरिवावष्टम् अवष्टम् द ईश्वरेण विगिदः सस्वत अवभासते यथा मेडी स्तम्भ आक्रमण पसवः संयोजिताः त्रिभिस्त्रिभिः सवनैः यथा स्थानम् मण्डलानि चरन्त्येवम् भगना गृहापजः एतस्मिन् अन्तर्बहिर्योगेण कालचक्रः आयोजिता ध्रुवयोः ध्रुवमेवावलम्ब्य वाजुनो दीर्यमाणा आकल्पान्तम् परिजङ्क्रमन्ति नभसि यथा मेघाः सेनादयो वाजुवशाः कर्मसारवजः परिवर्तन्ते एवम् ज्योतिर्गणः प्रगतिपुरुषयो संयोगात् अनुगृहीतः कर्म निर्मित गतजः भुवि न पतन्ति केशनैतज्योतिरनेकम् विचुमार संस्थानेन भगवतो वासुदेवस्य योगधारणायाम् अनुवर्णयन्ति यस्य पुच्छाग्रेवाक्षरजः कुण्डली भोजदेकस्य ध्रुवगुपकल्पितः तस्य लाङ्कूले प्रजापतिरग्निन्द्रो धर्मयति पुच्छमूले धाता विधाता च गट्यां सप्तऋषयः तत्तदक्षिणावर्त कुण्डलीभूतशरीरस्य यानुदगजनानि दक्षिणपार्श्वे तु नक्षत्राण्युपकल्पयन्ति दक्षिणाजनानि तु सव्ये यथा वसुमारस्य कुण्डला भोगम् संनिवेदस्य पार्श्वयोगो उभयोरप्यवजवः समसङ्ख्या भवन्ति पृष्ठे पदवीथि आकाश गङ्गा जोदरः पुनर्वसुपुष्यौ दक्षिणवामयोः शोण्यो राद्राश्लेषे च दक्षिणवामयोः पश्चिमयोः पादयोरभिचित् उत्तराषाढे दक्षिणवामयो नासिकयोर्यथासङ्ख्यम् श्रवणपूर्वाषाढे दक्षिणवामयो लोचनयोः धनिष्ठा मूलम् च दक्षिणवामयो कर्णयोः मखादीन्यष्टनक्षत्राणि दक्षिणाजनानि वामपार्श्वङ्क्रिषु युञ्जीतम् तथैव मृगशीर्षादीनि उदगजनानि दक्षिणपार्श्वङ्क्रिषु प्रातिलोम्येण प्रभुञ्जीत शतभिषाम् ज्येष्ठे स्कन्धजो दक्षिणवामजो न्यसेत् उत्तरागनावगस्य रथनागनो यमो मुखेषु चाङ्गारकः शनैश्चर उपस्थे बृहस्पतिः ककुतिवक्षस्यादित्यो हृदये नारायणो मनसि चन्द्रो नाभ्याम् उशनास्तनयो रश्विनौ बुधः प्राणापानयो राहुर्गणे केतवः सर्वाङ्गेषु रोम सर्वे तारागणः एव तदैव भगवतो विष्णो सर्वदेवतामजम् रूपम् अकनकः सन्ध्यायाम् त्रयतो वाग्यतो निरीक्षमाण उपतिष्ठेत नभो ज्योतिर्लोकाय कालाय आनः अनिमिषाम् पदये महापुरुषाय कपि धीमहि इति गृहर्क्षतारामजमाधिदेविकम् पापादकम् मन्त्रकृताम् त्रिकालम् नमस्यदगा स्मरतो वा त्रिकालम् नश्चेत् तत्कालजमाशुपापम् श्रीहरये नमः श्रीहरये नमः गोपिका